नमो नमः। स्वागतं सर्वेषाम् अत्र उत्तररामचरिते। मित्राणि, द्वितीयाङ्के तत्र भवद्भिः पठितम् एव यत् विष्कम्भके आत्रेयी वनदेवतयोः संवादेन कुशलवयोर्विद्याग्रहणादिवर्णनं लौकिकछन्दसः आविर्भावश्च नाटककारेण उत्तमरीत्या प्रतिपादितो वर्तते। तदनन्तरं पञ्चवट्यां दण्डकारण्ये च रामो वदति यत् अत्र मया स्थातव्यं गन्तव्यं वा इति, यतोहि मया स्वयमेव स्वकीया प्रिया सीता परित्यक्ता, अतः एव अहं दोषी अस्मि इति। रामः हिरण्यमयीं सीता प्रतिकृतिं निर्माय अश्वमेधं चकार। अनेन सीता परित्यागवृत्तान्तस्य स्पष्टता भवति। कुशलवयोर्विद्याग्रहणपाटवेन सह लोकोत्तराणां ऋषीणां जनानां च विषये अपि द्वितीय अंके विस्तरेण वर्णनं समायाति। शम्बूकरामयोः पञ्चवटी संदर्भे संवादाः विशेषरूपेण वर्णिताः सन्ति। अद्य वयं तृतीय अंकस्य प्रथमं भागं पठिष्यामः। तत्र येषां बिन्दूनां विषये वयम् अद्य ज्ञास्यामः ते बिन्दवः इत्थम् उल्लिखिताः सन्ति। प्रथमः कुशलवयोर्जन्मसंवत्सरः, सीतारामप्रवेशः, सीतारामसंवादः, प्रियपुत्रकः, कुशलवस्मरणं, जीवलोकस्य परिवर्तनं, वासन्तीरामसंवादश्च। छात्राः, एतेषाम् उपर्युक्तानां बिन्दूनां विषये अस्मिन् भागे वयं चर्चां करिष्यामः। तत्र सर्वप्रथमं नदीद्वयं प्रविशति रङ्गमञ्चे। एका नदी वदति, सखि मुरले किमसि सम्भ्रान्ता इव। एका नदी अपरां नदीं वदति। अपरायाः नद्याः नाम मुरला इति अस्ति। प्रथमायाः नाम अग्रे आयास्यति। तो सा वदति, सखि मुरले किं सम्भ्रान्ता इव असि। कथं सम्भ्रान्ता अस्ति। मुरला अगस्त्यस्य पत्न्या लोपामुद्रया गोदावरीं कथयितुं प्रेषितास्मि। जानासि एव एष वधूपरित्यागात् इत्युक्ते तस्याः कथनं तत्र नाटके विस्तृतरूपेण प्रतिपादितमस्ति। अत्र रामेण सीतायाः परित्यागः कृतः इति कारणेन एषा अत्र नाटकस्य अङ्कस्य आरम्भे विस्कम्भकरूपेण तत्र संकेतयति। रामः वधूपरित्यागात् जनैः निन्दितः इति। तेन च परिक्षीणो रामभद्रः तम् अवलोक्य कंपितम् इव मे हृदयम्। रामः परिक्षीणः अर्थात कृशकायः संजातः। तादृशं तं रामं दृष्ट्वा मम हृदयं कंपते। रामः संज्ञाशून्यो भवति चेत् तं जीवय। तस्याः कथनस्य अभिप्रायः, यदि अत्र रामः आयाति, सः संज्ञाशून्यः अर्थात मूर्छितः भवति चेत् त्वया जीवनीयः इति। अग्रे मोहे मोहे रामभद्रस्य जीवं स्वैरं प्रेरितैस्तर्पयेति। सम्मोहे, मोहे अर्थात सम्मोहने यदि रामः अत्र आगच्छति, सीतां विना सम्मोहितः भवति, तर्हि तस्य जीवम् अर्थात तस्य प्राणाः स्वैरं अर्थात मंदं शनैः अनधिक तीव्रवेगेन त्वया संतर्पणीयाः। त्वं संतर्पय तं प्रीणय इत्यर्थः। अग्रे तमसा मुरला नद्याः कथनं समर्थयति।
तमसा अपरायाः नद्याः नाम सा मुरलायाः कथनं समर्थयन्ती वदति उचितम् एव इति। एवं कथयन्ती सीतायाः दारकद्वयस्य जन्मवृत्तान्तं वदति। दारकद्वयम् अर्थात् बालकद्वयं, द्वयोः बालकयोः विषये सा चर्चां करोति। प्रथमं तमसा लक्ष्मणः सीतां वाल्मीकितपोवन समीपे परित्यज्य समागतः। अर्थात लक्ष्मणः वाल्मीकेः आश्रमस्य पार्श्वे सीतां त्यक्त्वा समागतः। सीता च पृथिवी भागीरथीभ्यां रसातलं नीता। गंगा च शिशुद्वयं महर्षेः आश्रमं प्रापितवती। गंगया कुशलवौ महर्षेः वाल्मीकेः आश्रमं प्रति प्रापितौ इति तत्र वर्णितमस्ति भवभूतिना। मुरला कथयति पृथिवी गंगा वाल्मीकि सदृशाः जनाः उपकारिणो भवन्ति एव। अर्थात एते सर्वेपि उपकारिणः अर्थात ये परेषाम् उपरि उपकारं कुर्वन्ति, परेषां हितं चिन्तयन्ति सदैव। यतोहि उपकारः तत्र भगवता वेदव्यासेन 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परिपीडनम् इति एवं कृत्वा उपकारः परोपकारः पुण्याय, उपकारस्य तौलनं पुण्येन कृतम्। अतः इत्युक्ते उपकारः महत् पुण्यं, तत्र पुण्यस्य कार्यमस्ति इति उपकारः करणीयः। कुशलवयोर्द्वादशतमो जन्म संवत्सरः। एवं अग्रे तमसा कथयति अद्य खलु आयुष्मतोः कुशलवयोः द्वादशस्य जन्म संवत्सरस्य संख्या मंगलग्रंथिः अभिवर्तते। अर्थात तौ बालकौ सीतारामचंद्रयोः बालकौ 12 वर्षदेशीयौ संजातौ स्तः। स्वहस्तावचितैः पुष्पैः सूर्यस्य पूजनं कुरु। इदानीं तमसा वदति यत् त्वया स्वहस्तैः आनीतैः पुष्पैः भगवतः भास्करस्य पूजनं करणीयं, यतोहि कुशलवयोः जन्मदिनम् अद्य अस्ति। मुरला रामभद्रः अपि आगत एव इति तर्कयामि। तर्कयामि इत्युक्ते मन्ये, चिन्तयामि। रामभद्रः अपि अत्र आगतः इति अहं मन्ये, अहं चिन्तयामि। मध्ये जानक्याः पञ्चवटी प्रवेशो भवति। तत्र जानकी आगच्छति, तर्हि तस्याः कथम् आगमनम् इति कविना लिखितं। करुणस्य मूर्तिरथवा शरीरिणी विरह व्यथेव वनमेति जानकी। जानकी कीदृशी अस्ति? करुणायाः मूर्तिः। अत्र करुणरसः अपि अंगीरसत्वेन स्वीकृतः एव कविना। तो सीता करुणस्य करुणायाः मूर्तिः अथवा शरीरिणी कापि स्त्री इव विरह व्यथा इव, विना उपमा अलंकारः, विरहस्य या व्यथा पीडा यत् कष्टं तद्वदेव सा जानकी वनम एति, वनम आयाति अत्र इति। एवं प्रकारेण अग्रे सीता प्रवेशः, सीतायाः रंगमंचे प्रवेशः भवति। ततः प्रविशति पुष्पावचय व्यग्रा करुणोत्सुक्यम् आकर्णयन्ती सीता। यथा तत्र मुरला उक्तवती कुशलवयोर्जन्मदिनम् अस्ति, पुष्पाणि चित्वा भगवतः सूर्यस्य पूजनं करणीयं। तो एषा पुष्पावचयं नाटयन्ती रंगमंचम् आयाति। अहो प्रिय सखी में वासंती व्याहरति इति। अहो तस्याः वासन्त्याः वचांसि निशम्य सीता कथयति इयं मे प्रिय सखी वासंती वदति व्याहरति। अनन्तरं तयोः संवादो तत्र भवति। विस्तरेण वर्णितः संवादः। तमसा कथयति श्रूयते यद् राजा जनस्थानम् आगतः इति। एवं श्रूयते यद् रामः अत्र आगतः। सीता वदति भाग्यमेतत्, इदं तु मम सौभाग्यं, राज्ञा राजधर्मो न त्यक्तः। राजा जनस्थानं समागतः, एतद् मम भाग्यं, यतोहि तेन राज्ञा राजधर्मः,
न त्यक्तः राजधर्मस्य पालनम् इदानीमपि क्रियते इति भावः। सीता तमसयोः संवादो भवति, नेपथ्ये रामो वदति। नेपथ्यात् रामस्य ध्वनिः, यत्र द्रुमा अपि मृगा अपि बन्धवो मे, यानि प्रिया सहचरश्चिरमध्ववात्सम्, एतानि तानि बहुनिर्झरकन्दराणि, गोदावरी परिसरस्य गिरेस्तटानि। एवं प्रकारेण रामः अत्र नेपथ्ये वदति, यत्र अर्थात यस्मिन् प्रदेशे यस्मिन् स्थाने द्रुमाः वृक्षाः मृगाः हरिणादयः ते मम बन्धुबान्धवाः इव आसन्, अपि च यानि प्रियासहचरः चिरम् अध्यवात्सं, यत्र यानि मया सह तत्र प्रिया सहचर इव उषितवन्तः निवासं कृतवन्तः, एतानि तानि बहुनिर्झरकन्दराणि, एतानि बहुनिर्झराणि यत्र सन्ति, निर्झर अर्थात जलप्रपाताः, कन्दराः कन्दराणि इत्युक्ते गुहाः, तद् गोदावरी नद्याः तथा च गिरेस्तटानि, तत्र गिरिः कश्चन पर्वतः, तस्य पर्वतस्य अधः गोदावरी नदी प्रवहति, तस्याः गोदावर्याः नद्याः इमानि तटानि सन्ति। अर्थात अहं पूर्वं येषु स्थानेषु समागतः आसम्, इदानीं तदेव स्थानं मया पुनः प्राप्तम् इति भावः अत्र वर्णितः। वसन्ततिलका इति वृत्तम् अत्र अस्ति। उक्ता वसन्ततिलका तभजा जगौगः इति लक्षणं। सीता, हा कथम् आर्यपुत्र एव तमसे धारय माम्। सीता वदति रामस्य ध्वनिमाकर्ण्य, अयम् आर्यपुत्रः एव तमसे, सा इत्युक्ते निश्चेतना, तत्र पतितुं नाटयन्ती वदति, तमसे मां धारय, माम् अवधारय, मां गृह्णातु इति, नो चेत् अहं पतिष्यामि। एवं प्रकारेण मूर्छिता भवति सीता तत्र मञ्चे। अनन्तरं सीतारामसंवादः अग्रे आयाति। नेपथ्ये रामः पुनः वदति यत् पञ्चवटी दर्शनेन हृदयस्य शोकानलः सहसा नियन्त्रणरहितः प्रपीडयति माम्। हा प्रिये जानकी, शोकानलः अर्थात् शोकस्य अनलः अग्निः पावकः इत्युक्त्वा रामस्तत्रैव मूर्छितो भवति। तत्र नाटके यथा वर्णितं रङ्गमञ्चे एवं प्रदर्शयन्ति, रामः सीतां स्मरन् हा प्रिये जानकी इति कथयन् तत्र मञ्चे एव मूर्छितः भवति, अधः पतति च। सीता, हा धिक्, मूर्छित एव पुत्रः, अयम् आर्यपुत्रः अर्थात् रामः मूर्छित एव अर्थात् चेतनाशून्यः सञ्जातः। भगवती तमसे जीवय आर्यपुत्रं, तमसां निर्दिशति, त्वम् आर्यपुत्रं जीवय, उत्थापय, अत्र जलं प्रक्षिप्य कथञ्चित् चेतनाम् आनय अस्य इति। तमसा त्वमेव ननु कल्याणि सञ्जीवय जगत्पतिं, प्रियस्पर्शो हि पाणिस्ते तत्रैष निरतो जनः। अत्र रामस्य कृते जगत्पतिः अर्थात् जगतः यः पतिः सः जगत्पतिः, तं तादृशं जगत्पतिम् इति द्वितीयायाम् एकवचने षष्ठी तत्पुरुष समासः। त्वमेव ननु कल्याणी, हे कल्याणी, हे सीते, त्वमेव एतं जगत्पतिं रामं संजीवय, त्वमेव जीवयितुं शक्नोति, यतोहि तव पाणिः प्रियस्पर्शः, प्रियः स्पर्शः यस्य सः प्रियः स्पर्शः अर्थात् जानक्याः पाणेः हस्तस्य करस्य स्पर्शः रामस्य कृते प्रियः, महान् प्रियः। तस्मात् यदि भवती रामं स्पृशति तर्हि एषः तत्कालं कदाचित् उत्तिष्ठेत्, अतः त्वया एव अस्य स्पर्शः विधेयः, येन एषः जागरितः भविष्यति। यतोहि तत्र एषः निरतः जनः, यतोहि त्वामेव इच्छति, त्वामेव भवतीमेव कामयति इति। अनन्तरं रामः, हन्त भोः किमेतत्, एतत् किं सञ्जातम् इति साश्चर्यं वदति। सीतायाः स्पर्शेण रामः प्रसन्नः। तदा रामः कथयति, स्पर्शः पुरा परिचितो नियतं स एव,
संजीवनश्च मनसः परितोषणश्च संतापजां सपदि यः परिहृत्य मूर्छाम् आनंदनेन जडतां पुनरातनोति। सीतायाः स्पर्शं यथा सा उक्तवती सीतायाः सखी सीतां, तर्हि सीता स्पर्शं कृतवती। सीतायाः स्पर्शं विज्ञाय रामः कथयति अयं स्पर्शः पुरा परिचितः। अर्थात पूर्वं सीतारामौ उभौ अपि परस्परम् आलिङ्गनादिकं कृतवन्तः, एतस्मात् कारणात् सः सीतायाः स्पर्शस्य तत् जानाति अनुभवम्। एषः स्पर्शः पुरा परिचितः, नियतं स एषः नूनं निश्चयेन सः स्पर्शः स एव अयं स्पर्शः। कीदृशः स्पर्शः? संजीवनः। संजीवनः अर्थात मूर्छां प्राप्तस्य जनस्य कृते पुनः संजीवनीवत्, यथा तत्र हनुमान् यदा लक्ष्मणः मूर्छितः बभूव तदा हनुमान् तत्र संजीवनीं औषधं संजीवनीम् आनीय तं जीवितवान्, सः जीवितः अभवत्। तो तथैव एतस्याः स्पर्शः अपि जीवनकारकः। मनसः परितोषणश्च, मनसि महान्तं सन्तोषं जनयति अयं स्पर्शः। संतापजां सपदि यः परिहृत्य मूर्छां, ये संतापे जाताः संतापपीडिताः जनाः ते संतापजाः तु संतापजानां तादृशानां जनानां सपदि अर्थात झटिति शीघ्रमेव मूर्छां परिहृत्य मूर्छायाः हरणं विधाय आनंदनेन आनंदम उत्पादयति। अथ च आनंदम एव नहीं अपितु आनंदातिरेकम अतिशयम आनंदम, आनंदनेन पुनः किं जड़तां पुनरातनोति। अत्र विरोधालंकारः प्रतिभाति मे। आनंदेन पुनः जड़ता कथम? अत्र जड़तायाः कथनस्य अभिप्रायः यां यः इच्छति, रामः सीतां बहु दिनेभ्यः द्रष्टुम् इच्छति किन्तु सहसा तस्याः एव स्पर्शः प्राप्तः इति कृत्वा सः तेन आनंदेन पुनः बहु आनंदितः जातः, तेन जड़ता प्राप्ता तेन पुनः। तो अतः विरोधालंकारः वसन्ततिलकं वृत्तम् इति। अत्र सीता एतावदेव इदानीं मे बहुतरं, सीतायाः कृते रामेण उपर्युक्तानि वचनानि उक्तानि, तर्हि सीता अतीव प्रसन्ना। एतावदेव मम कृते बहुतरम् अर्थात बहु किमपि अस्ति, अतः अधिकम् अहं किमपि नेच्छामि इति। रामस्य संशयः प्रदर्शितो वर्तते तत्र, किं सा सीता देवी न आसीत्? यतो हि सीता तत्र न दृश्यते स्म। कारणं तत्र भगवत्याः भागीरथ्याः गोदावर्याश्च शक्त्या सीता अदृश्या इव आसीत्। एवं तत्र उल्लेखः कृतः नाटककारेण। सीता माम आर्यपुत्रो मार्गिष्यते, अर्थात मम अन्वेषणं करोति, मम अन्वेषणं करिष्यति सः इति। भवतु पश्यामि, हा प्रिये जानकी, रामः भवतु पश्यामि इति उक्तवान्। सीता तमसे तथा निष्कारण परित्यागिनोपि दर्शनेन कीदृशः मे हृदयानुबन्धः इति न जानामि। कारणं विना मम परित्यागः कृतः, येन तस्य दर्शनेन पुनः तं प्रति मम मनसि यः अनुरागः, या प्रीतिः, यत् प्रेम अत्र संजायते, तो तद् विषये अहं न जानामि इति कथयति सीता। अर्थात अतिशयं प्रेम तत्र प्रेम प्रकटयति। पुनः तमसा जानामि वत्से जानामि। तो सीतायाः रामं प्रति या श्रद्धा, यः विश्वासः, यत् प्रेम तदहं जानामि। द्रवीभूतं प्रेम्णा तव हृदयमस्मिन् क्षण इव। तो तमसा वदति भवत्याः हृदयम् अस्मिन् क्षणे तस्मिन् रामे प्रेम्णा द्रवीभूतम्, अर्थात भवत्याः अतिशयं प्रेम तत्र रामं प्रति अस्ति। हृदयं द्रवीभूतम् अर्थात द्रवितं हृदयं जातम्, अतिशयं प्रेम भवती प्रकटयति। रामः देवी प्रसाद इव मूर्तस्ते स्पर्शः स्नेहार्द्र शीतलः अद्याप्यानंदयति मां त्वं पुनः क्वासि नंदिनी। हे देवी,
प्रसाद इव मूर्तस्ते। प्रसाद अर्थात प्रसन्नतायाः मूर्तिः। भवत्याः स्पर्शः स्नेहेन आर्द्रीभूतः, तस्मात् शीतलः भवत्याः स्पर्शः। तो अद्य अपि माम् आनन्दयति, माम् अद्यापि सुखयति, सुखिनं करोति मां रामं। तर्हि त्वं पुनः हे नंदिनी त्वं मया न दृश्यते, अहं त्वां द्रष्टुम् एव न शक्नोमि, त्वं पुनः कुत्र असि, मम सम्मुखे आयातु इति। एवं प्रकारेण रामः प्रियापुत्रकः, प्रियायाः पुत्रकः इति प्रियापुत्रकः। प्रियपुत्रकः अर्थात कस्यचित् गजस्य यः शावकः सः अत्र प्रियापुत्रकः। सीता पूर्वं तमेव स्वपुत्रवत् पालितवती इति कारणतः रामसीतयोः संवादो भवति। सीता कः इदानीं मम पुत्रस्य रक्षायै अग्रे आयास्यति। गजस्य शावकं दर्शयन्ती रामं कथयति। रामः क्वासौ दुरात्मा यः प्रियायाः हरणं कृतवान् पूर्वम्। अत्र हरिण तत्र सुवर्णमृगप्रसङ्गः स्मर्यते रामेण। सुवर्णमृग व्याजेन सीतायाः हरणं कृतवान् रावणः। तो तस्यापि अग्रे वर्णनम् आयाति। तत्र जटायोः मरणम् अपि स्मरति सीता। अस्यैव भागस्य अन्ते तस्य वर्णनम् अहम् अग्रे करिष्यामि। तो अत्र रामः कथयति अहमस्मि, अहं करिष्यामि भवत्याः पुत्रकस्य रक्षणं। वासन्ती वदति तत्र जटायुशिखरे, ये अत्रैव आगतम् इति। जटायुशिखरे जटायोः नाम निशम्य एव सीता भृशं दुःखिता भवति। सा यदा लक्ष्मणरेखाम् उल्लङ्घ्य सीता बहिर्गत्वा तत्र रावणाय भिक्षां ददाति। रावणः साधुवेषं परित्यज्य पुनः स्वकीयं तत्र मुख्य वेशे आगत्य सीतायाः हरणं करोति। मध्ये जटायुः रावणेन सह आकाशमार्गे पुष्पविमाने युद्धं करोति। तत्र रावणः स्वपरशुना तस्य पक्ष्मणोः कर्तनं करोति, तस्य मृत्युः भवति। तो तदा सीता वदति हा तात। जटायोः कृते तात इति शब्दस्य संबोधनम् इति संबोधनपदं प्रयुक्तम्, इत्युक्ते तस्य महान्तं सम्माननं करोति स्म सा। यतोहि सः तस्याः सीतायाः पितुः मित्रम् आसीत्। हा जटायो शून्यं त्वया विना इदं जनस्थानम् इति। त्वया विना इदं जनस्थानं यत्र इदानीं वयं सञ्चरामः स्मः, एतद् स्थानं शून्यं प्रतिभाति। सीता दुःखिता भवति। अत्र मन्दाकिनी प्रभावात् यथा मया पूर्वम् उक्तमेव आसीत्, वासन्ती रामश्च सीतां न पश्यतः। सीता अदृश्या इव तयोः द्वयोः कृते, अन्ये तु द्रष्टुं शक्नुवन्ति। सीता अहो ईदृशो मे पुत्रकः संवृत्तः। गजस्य शावकं दृष्ट्वा, तो गजशावकं दृष्ट्वा सीता वदति ईदृशो मे पुत्रकः संवृत्तः, अर्थात एतावान् बलशाली बलवान् दीर्घः उन्नतः स्थूलः मम पुत्रकः संजातः। तो तस्य अयं गजशावकः, अत्र मया स्पष्टम् एव लिखितं, तावद् ईदृशो जातः तौ पुनर्न जानामि कुशलवौ एतावता कालेन कीदृशौ संवृत्तौ इति। गजशावकस्य व्याजेन आत्मनः द्वयोः अपि पुत्रयोः स्मरणं करोति सीता। अनन्तरं तौ कीदृशौ स्तः तमसा वदति यादृशोऽयं तादृशौ तौ अपि। यादृशः अयं गज शावकः अस्ति तादृशौ एव तौ अपि। यतोहि 12 वर्षाणि तयोः अपि अतीतानि, एतस्य अपि 12 वर्षाणि अतीतानि। व्यतीते 12 वर्षे एषः अपि एतादृशः सञ्जातः चेत् तौ अपि। सीता ईदृशी अहं मन्दभागिनी, अहम् एतादृशी मन्दभागिनी अस्मि, मन्दभाग्या अस्मि, यस्याः न केवलं निस्सहः आर्यपुत्रविरहः अपितु पुत्रविरहः अपि। सीता कथयति अहम् अर्थात मम न केवलम् अहं रामेण वियुक्ता, रामेण सह मम विप्रयोगः सञ्जातः, प्रत्युत मम द्वयोः पुत्रयोः अपि अहम् अनेकानि वर्षाणि यावत् दर्शनं कर्तुं न शक्तवती, अतः मन्दभागिनी अहम्, आत्मानं वदति।
अग्रे सीता बालानां काकलीं तेषां विहसितं वर्णयति। बालानां काकलीं वाचं वयं सर्वे जानीमः एव। कान् खलु मानवान् सा वाक् न आनन्दयति, अर्थात् सर्वान् एव आनन्दयति। यदा लघु लघु बालकाः गृहे इतस्ततः अटन्तः भ्रमन्तः हसन्तः काकलीं वदन्ति तदा वयं सर्वेपि आनन्दिताः भवामः। तदेव स्मरति सीता। तमसे इदानीं वत्सयोः पितुः सन्निधानेन क्षणमात्रं संसारिणी अस्मि संवृत्ता। हे सखी, वत्सयोः पितुः सन्निधानेन, यतोहि रामः तत्र अस्ति तस्याः पार्श्वे, तो वत्सयोः स्मरणेन क्षणमात्रं, क्षणस्य कृते अहमपि संसारिणी, यथा सांसारिकाः जनाः, यतोहि संसारिणी अस्मि संवृत्ता इत्यनेन तत्र सीतायाः दैवत्वम् अपि प्रकटितं तेन भवभूतिना। यतोहि सा देवी अस्ति इति कारणतः तस्याः पुत्रयोः स्मरणं करोति। यथा सांसारिकाः वयं स्वकीय अपत्यानां पुत्राणां संस्मरणानि श्रुत्वा स्मरणं कृत्वा च आनन्दिताः भवामः, तद्वदेव अग्रे तत्र वर्णनम् आयाति। अपत्यम् अथ च दम्पतिः इति अत्र पदद्वयं विशिष्टरूपेण उल्लेखनीयम्। अन्तःकरणतत्त्वस्य दम्पत्योः स्नेहसंश्रयात् आनन्दग्रन्थिरेकोऽयम् अपत्यमिति वध्यते। अर्थात अंतःकरण तत्वस्य मनसः तत्वस्य दंपत्योः स्नेह संश्रयात्। दंपत्योः अर्थात पत्न्याः पत्युश्च दारापत्योः तयोः स्नेहवशात् स्नेहकारणात् आनन्दग्रन्थिः एकः विशिष्टः आनन्दस्य ग्रन्थिः अयं किं बध्यते अपत्यम् इति बध्यते, अर्थात बध्नाति, तत्र माया मोहपाशे बध्नाति, एतत् अपत्यं। तो कथं न तामपि सीतां कतिपय कुसुमोद्गमः कदम्बः प्रियतमया परिवर्धितोऽयमासीत्। सीतायाः कृतानि कार्याणि स्मरन्ति, मुरला तमसा इत्यादयः। अयं कदम्बवृक्षः कतिपय कुसुम उद्गमः, यदा कतिपयानि एव कुसुमानि समागतानि आसन् तदा प्रभृति अनया सीतया अयं तरुः परिवर्धितः इति। वासन्ती कथयति, एतत्तदेव कदलीवनमध्यवर्ती कान्तासखस्य शयनीयशिलातलं ते अत्र स्थिता तृणमदात् बहुशो यदेभ्यः सीता ततो हरिणकैर्न विमुच्यते स्म। स्मरन्ति एतत् ते तदेव शयनीयं शिलातलम् अस्ति कदलीवन मध्यवर्ती कान्तासखस्य ते। कदलीवनस्य मध्यभागे स्थितम् एतद् शयनीयं च तद् शिलातलम् इति। शयनीयशिलातलम् अर्थात कर्मधारयः, तो तदेव शिलातलम् एतद्। अनन्तरं अत्र स्थिता सीता तेभ्यः मृगेभ्यः बहुशः तृणम् अदात्। बहुशः अर्थात बहुवारं तृणं शकलं घासं च प्रदत्तवती। एतस्मात् कारणात् बहुधा तृणशकलानि सीता दत्तवती। तत्कारणतः सा सीता तत्र हरिणकैः मृगैः न विमुच्यते स्म, अर्थात न त्यज्यते स्म। ते न त्यजन्ति स्म अत्र उपविष्टां सीतां, यतोहि सा स्निह्यति स्म तेभ्यः सर्वेभ्यः अपि। अयं भावः। अग्रे जीवलोकस्य परिवर्तनम्। इदानीं सीता चिन्तयति, पूर्वं यदा समागता आसं तदानीम् एतद् स्थलं भिन्नमेव आसीत्, इदानीं पश्यामि चेत् इदानीं सर्वं परिवर्तितमस्ति। अतः अत्र किं किं परिवर्तितं? सीता वासन्तीं वदति यत् शिलातलं दर्शयन्त्या त्वया किं कृतं? शिलातलं भवती दर्शितवती, तर्हि किं जातं? वासन्ती वदति, सखी सीते कथं न पश्यसि रामभद्रस्य अवस्थां?
रामभद्रः कृशः सञ्जातः शोकाकुलः अस्ति तर्हि तस्य रामभद्रस्य अवस्था अपि नूनं त्वया दर्शनीया। तमसा सीताम् आलिङ्ग्य, सीतायाः आलिङ्गनं कृत्वा अग्रे कथयति, स्नपयसि हृदयेशं स्नेहनिस्यन्दिनी ते धवलबहलमुग्धा दुग्धकुल्येव दृष्टिः। सा कथयति, स्नपयति अर्थात स्नानं कारयति, हृदयेशं प्राणेश्वरं, हृदयस्य यः ईशः सः हृदयेशः तं हृदयेशम् इति एवं प्रकारेण स्नेहनिस्यन्दिनी, स्नेहसिक्ता स्नेहरसपरिपूर्णा या भवत्याः दृष्टिः कीदृशी दुग्धकुल्या इव, दुग्धस्य कृत्रिमा नदी इव। तत्र अमरकोशकारेण कुल्या इत्यस्य कृते कृत्रिमा नदी इत्यपि उल्लिखितं। तो अतः यथा दुग्धस्य कृत्रिमा कुल्या काचित् नदी, लघ्वी नदी, तो तद्वद धवल बहल मुग्धा, मुग्धा मोहिनी भवत्याः या दृष्टिः अस्ति सा धवला श्वेता। कारणं नेत्रयोः कज्जलराहित्यम्, अनेन स्पष्टं भवति अत्र कज्जलं नास्ति नेत्रयोः, एतस्मात् कारणात् नेत्रेपि धवले, तत्र धवल बहुला बहुतरं धवलं नेत्रं यत् तद् धवल बहल मुग्धा या दृष्टिः अस्ति। अत्र उपमा अलङ्कारः तु भवत्याः दुग्धकुल्या इव श्वेता दृष्टिः, मुग्धा दृष्टिः स्वकीयं प्राणेश्वरं रामं स्नपयति इव। एवं प्रकारेण अग्रे वासन्ती रामसंवादः, पंचवटीम् आश्रिताः परस्परं वार्तालापं कुर्वन्ति। वासन्ती वदति, पुनः अयं देवो रामः स्वयं वनमागतः, एषः पुनः स्वयमेव वनं समागतः अस्ति। वासन्ती रामं पृच्छति, महाराज अपि कुशलं कुमारलक्ष्मणस्य? वासन्ती वदति, भवतः अनुजः यः लक्ष्मणः तस्य सर्वं कुशलं, कुशली अस्ति सः। रामः अश्रुतम् इव अभिनयति, यथा तेन न श्रुतं स्यात् तद्वद अभिनीय अनन्तरं वदति, किं वदति, भवति मम विकारः तेषु दृष्टेषु कोऽपि द्रव इव हृदयस्य प्रस्तरोद्भेदयोग्यः। पूर्वतनवृत्तानि अहं यदा स्मरामि तदा मम मनसि, मम हृदये कश्चन विकारः उत्पन्नः भवति। कीदृशः सः विकारः? सः विकारः प्रस्तर उद्भेद योग्यः, अर्थात यः प्रस्तरे अपि छिद्रं कर्तुं शक्नोति, तादृशः विकारः। द्रव इव हृदयस्य, यथा हृदयं द्रवितं भूतं तत्र द्रवितं भवति तद्वदेव तादृशः विकारः, अर्थात हृदये पीडा काचित् भवति, अतः सः अश्रुतम् इव अभिनयति स्म। एवं प्रकारेण वासन्ती पुनः पृच्छति, अनयोः संवादः प्रचलति दीर्घकालं यावत्। तत्र भवभूतिना रामस्य वासन्त्याः संवादः सम्यक् रूपेण वर्णितः अस्ति। अत्र अहं समयाभावकारणतः संक्षेपरूपेण एव उक्तवान् अस्मि, बहु अधिकं न वदामि। अस्य तृतीय अङ्कस्य यः अवशिष्टभागः, तम् अवशिष्टभागं वयं